प्रतिदिनं संस्कृतप्रवचनं भवति। प्रवचनस्य अनन्तरम् एकं सामूहिकचित्रं स्वीकुर्मः, ग्रूप् फोटो। सभाय नमः। सर्वेभ्यः स्वागतम्। वेदमयीं नादमयीं बिन्दुमयीं परपदोऽद्य बिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रगतिमयीं नौ विश्वविगतिमयीं सभाय नमः। त्रिंशद्दिवसीय संस्कृतभाषाशिक्षणमध्ये इतः पूर्वं महोदयया उक्तरीत्या प्रतिदिनम् एकं व्याख्यानं भवति। यतोहि संस्कृतक्षेत्रे कृतभूरिपरिश्रमाणां महतां विदुषां व्याख्यानानि प्रतिदिनम् एकं व्याख्यानं भवति। तत्र सम्भाषणकौशलेषु ह्यः महोदयेन उक्तरीत्या श्रवणम् अत्यन्त विशेष कौशलम्। अतः यतोहि संस्कृत व्याख्यान विषयं संस्कृते भिन्न भिन्न विषयाः अनेके विषयाः भवन्ति। तेषु एकस्मिन् विषये एकस्य पण्डितस्य व्याख्यानं प्रतिदिनं भवति। तथा ह्यः व्याख्यानद्वयं, यतोहि उद्घाटनसत्रे एव विषयाधारितं व्याख्यानं नास्ति, किन्तु गौरवप्रभाकरशर्ममहोदयानाम् अनन्तरं नरेन्द्रकाप्रेवर्याणाम् अनन्तरं तत्र अस्माकं निदेशकवर्याणां व्याख्यानानि अभवन्। इदानीम् अद्य द्वितीयहनि प्रथमं व्याख्यानं तत्र अस्यां व्याख्यानपरम्परायां प्रथमं व्याख्यानं दातुम् अवधानविद्या इत्यंशं प्रलीकृत्य अस्मान् उद्बोधयितुं संस्कृतपरिषदः आह्वानम् अङ्गीकृत्य अत्र समुपस्थिताः सन्ति। श्रीमन्तः आचार्य PTGV रङ्गाचार्युलु महोदयाः महान्तः विद्वांसः तत्र विजयनगरतः एते अत्र अस्मिन् कार्यक्रमे भवतः उद्बोधयितुम् अत्र समुपस्थिताः सन्ति। भवतां पक्षतः, बद्धपक्षतः, संस्कृतपक्षतः तेभ्यः स्वागतं व्याहरामि। अत्र लघु परिचयं एतेषां, किन्तु एते महान्तः विद्वांसः, किन्तु तेषामेव समयः अधिकः देयः इति मत्या तत्र PTGV रङ्गाचार्य महोदयाः अत्र संस्कृत सीतारामबाग् कलाशाला उभयवेदान्तवृत्तिनी संस्कृतकलाशालायां श्रीमान् षडगोपरामानुजाचार्य स्वामिनां सकाशे तत्र अध्ययनं कृतवन्तः एते महाशयाः। एवं तत्र सीनियर संस्कृत लेक्चरर महाराजा प्रभुत्व संस्कृत कलाशाला विजयनगरस्थ संस्कृत कलाशालायां कार्यं कृत्वा 30 वर्षपर्यन्तं तत्र कार्यं कृत्वा अध्यापकरूपेण कार्यं कृत्वा विरमणं कृतवन्तः। अनन्तरं तत्र विभिन्नशास्त्रेषु एते कृतपरिश्रमाः, तत्र एतैः महानुभावैः अनेके तत्र पुरस्काराः प्राप्ताः सन्ति। तत्र सूर्यसदन आस्थानपण्डिता इति दैवज्ञरत्न, संस्कृत कलाप्रपूर्ण, संस्कृत भाषाधुरीण, संस्कृत नव्य शतावधानी एवं कालिदास प्रतिस्पर्धी, संस्कृत विज्ञान भारती, संस्कृतांध्र भाषा कंठीरव इत्यादि अनेक बिरुदबाजाः सन्ति एते महाशयाः। एवमेव तत्र एतैः महाशयैः नैके ग्रन्थाः रचिताः सन्ति। ते च ग्रन्थाः श्रीकृष्णानन्दतीर्थ पूजाकल्पं,
श्री कूर्मनाथ सुप्रभातं, श्री धर्मशास्त्र सुप्रभातं, कन्यका परमेश्वरी सुप्रभातं एवं सूर्यदेवर सुप्रभातं, श्रीकाकुलांध्र महाविष्णु सुप्रभातं, रंगनायक सुप्रभातं, करतल संस्कृतं यत्र भवादृशां ये संस्कृतं प्रविष्टाः इदमिदानीं प्रवेशं कुर्वन्ति तेभ्यः अत्यन्त उपयोगकरः ग्रन्थः अयं करतल संस्कृतम् इति। तत्र नवव्याकरणमुలు మన మహర్షులు ఆధునిక విజ్ఞానము అష్టవిధ క్రియాः एवं तत्र రంభాషిక సంవాదः ఆచార్య సూక్తులు నిత్య సత్యాలు అష్టోత్తర శతధర్మ సూక్ష్మాలు एवं तत्र సంస్కృతాంధ్ర పంచ మహాకావ్యాలు ఒక పరిశీలన నవరస రూపకం సంస్కృత నవ్య శతావధాన సంస్పర్శిని इत्येवं तथैव महाकवि कालिदास काव्य शतावधान संस्पर्शिनी वृक्षहितोपदेशः इत्येवं प्रकारेण तत्र बहु ग्रन्थकर्तारः सन्ति एते महाशयाः अस्माकम् एवं तत्र नैके ग्रन्थाः इदानीं तत्र नैकेषां ग्रन्थानां रचना प्रक्रिया इदानीं अनुवर्तमाना वर्तते। एवं संस्कृतप्रचारे कटिबद्धाः एते महाशयाः यत्र कुत्रापि वा भवतु तत्र संस्कृतप्रचारार्थं तत्र अवश्यम् आगत्य तेषां योगदानम् अवश्यं कुर्वन्ति। अतः एतादृशाः महाशयाः अस्माकं महाजनो येन गतस्सम्बन्धः इत्युक्तरीत्या तत्र एतेषां महाशयानाम् अस्माकं भाग्यवताः अत्र उपस्थिताः सन्ति। तेभ्यः पुनरेकवारं स्वागतं व्याहरन् व्याख्यानं प्रारम्भं कुर्वन्तु इति अहं सर्वे प्रार्थये। द्वयमस्ति द्वयमस्ति दर्शय पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विशेषवित्पारिषदेषु नाथा विदग्धगोष्ठीसमरं गणेषु जिगीषतो मे कवितार्थिकेन्द्रात् जिह्वाग्रसिंहासनमभ्युपेयाः। नमो नमः। नमस्ताय। संस्कृतपरिषत् पक्षतः सजायमान 30 दिवसीय भाषाकौशल शिक्षणकार्यक्रमः गतदिने एव आरब्धः स्यात्। उदाहरणार्थं द्वितीयदिवसः। अत्र मम भाग्यं कल्पितवन्तः सर्वे महानुभावाः, तेभ्यः मम कृतज्ञताञ्जलिं समर्पयामि। श्रोतुमपि आगतवन्तः भवन्तः सर्वे
भवतीनां सर्वेषां कृते भवतां सर्वेषां कृते आहत्य सद्भवतां सर्वेषां वक्तुं शक्यते स्त्रीलिङ्गं पुंलिङ्गं मेलनं कुर्मः चेत् पुंलिङ्गं वक्तुं शक्नुमः ज्ञानति किल पुंलिङ्गालु स्त्रीलिङ्गालु కలిసినప్పుడు పుంలింగ పదంతోనే మొత్తం అంతా వ్యవహారం చేస్తుంది తప్పులేదు మాకు రాలేదు మాకు 33% రిజర్వేషన్ వస్తుంది మీకు అందులో ఉండాలి 33% ఇంటి బస్సులు ఏంటంటే మీరు శుభం इदानीं वस्यानेषु आन्ध्रप्रदेशे तेलङ्गानाप्रदेशे च बह्व्यः महिलाः एव सन्ति वस्याने 45 स्थानानि सन्ति तत्र 5 स्थानानि तेषां कृते आरक्षणं कृतं तेषां कृते पुरुषाणां कृते आरक्षणं कृतं 4 स्थानानि महिलानामेव ते एव आक्रमणं कुर्वन्ति केचन तदा अपि च उपयोगः अस्ति एकः वेदिकायां विद्यमानशाटिकाः तेषाम् उपयोगः इदानीम् पूर्वतः सर्वेषां शाटिकाः बहवः शाटिकाः आसन् तदा केवलं गृहे एव स्थितः अतः शाटिकानाम् उपयोगः नास्ति केवलं किमपि वा दत्त्वा तस्य भ्रमन्ति इदानीं बहिः गमनार्थं नूतनशाटिकाम् आनीय प्रतिदिनम् एकां शाटिकां धृत्वा सर्वे परिभ्रमणं कुर्वन्ति बहु समीचीनमस्ति तादृश अस्तु अतः सर्वेषामपि एकवारं कृतज्ञताञ्जलिं समर्पयामि मह्यं प्रदत्तः विषयः अस्ति अवधानकला परिचयरूपेण तदेव किल अवधानकला विषयपरिचयः संस्कृते वदामि वा आन्ध्रभाषायां वदामि वा संस्कृते वदामि वा आन्ध्रभाषायां वदामि वा संस्कृते वदामि वा अस्माकं गुरवः आसन् अल्लिकट्टिमहोदयाः तिरुपतिविद्यापीठे तिरुपतिसंस्कृतविद्यापीठे गुरवः आर् एन् अल्लिकट्टिमहोदयः आगतवान् वा न वा इति प्रश्नं करोति न वा इति वदति सः समाधानमपि आगतवान् वा न वा इति न वा इति तदा वा इति प्रश्नः किल तदा गुरूणां स्मरणं करणीयमिति मया अवधानं नाम एकत्र दृष्टिनिक्षेपः अस्माकं दृष्टिनिक्षेपः एकत्र कुर्मः तावत् अवधानं नाम तदेव दृष्टिः अवधानं धारणा प्रारम्भ अवधानपदस्य प्रारम्भः वेदावधानी इति वदन्तः पूर्वं ऋग्वेदावधानी सामवेदावधानी अवधानं नाम तत्रैव सः दृष्टिं स्थापितवान् कुत्र वेदविषये तत्र घन जट क्रम इत्यादि विषये तत्र दृष्टिं संस्थाप्य तस्य धारणां कृतवान् तदेव वक्तुं समर्थः सः तस्य प्रारम्भे तस्य नाम एव आगतम् अवधानी अनन्तरकाले तस्य किञ्चित् इतोपि अधिकरूपेण व्यवस्थां कल्पयित्वा नूतनप्रक्रियाम् आरब्धवन्तः अवधानस्य विषये कीदृशी प्रक्रिया सा इति चेत् एकः पण्डितः उपविशति तत्र विषयाः सामान्यतः वदामि अष्टावधानी वयं सर्वे जानीमः प्रसिद्धमस्ति ततः पूर्वं तिरुपतिवेङ्कटकविमहोदयाः तत्र युग्म कविद्वयम् इति जन्तकौली इति तदनन्तरं कोप्परपु वेङ्कटकौली इत्यादि पिङ्गळिपाटूरि इति तत्र बहवः अवधानिनः आसन् तस्मिन् समये तिरुपतिवेङ्कटकौली महोदयैः स्वागतं महोदय अनन्तकृष्णमहोदय अवधानरूपेण समाहितः शतावधाने सः तिरुपतिवेङ्कटकौलु कविद्वयं दिवाकरतिरुपतिशास्त्री चल्लपिल्ल वेङ्कटशास्त्री मिलित्वा अपि ततः एकं नाम तिरुपति इति यतः वेङ्कट इति योजनं कृत्वा तिरुपतिवेङ्कटकौमुदी स्थापितः तेषां कृते तेषाम् अवधानं द्रष्टुं बहवः श्रोतुं च बहवः तत्र आगतवन्तः तदनन्तरकाले मध्यकाले एव माडगुलनाथशर्ममहोदयः यदा आगतवान् समाजे अवधानं नाम अष्टावधानं शतावधानं पञ्चशतावधानं सहस्रावधानं पञ्चसहस्रावधानं
क्रमक्रमः अग्रे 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 उपरि उपरि तस्मिन् समये सर्वेषां दृष्टिः तत्रैव अभवत्। यदा तत्र नाम्पल्लि मध्ये तेलुगु विश्वविद्यालयप्राङ्गणे तत्र पब्लिक् गार्डन् अस्ति तत्र सः कृतवान् भवान् तत्र जनाः उपविष्टवन्तः आसन्देषु अतिरिक्तया स्थित्वा एव पदान् दृष्टवन्तः। सायङ्कालस्य कार्यक्रमस्य कृते प्रभाते एव आगत्य तत् वस्तुं प्रापयित्वा आरक्षणं कृत्वा गत्वा पुनः भोजनादिकं कृत्वा पुनः आगच्छति स्म। तादृशजनबाहुल्यस्य तस्य अवधानविद्या तस्य विद्या जनबाहुल्यस्य हृदयेषु पराजिता। तथा कृतवान् सः। तदनन्तरं बहवः सन्ति अवधानिनः। वयम् एकं विषयं स्वीकुर्मः, अष्टावधानम् इति वयं स्वीकुर्मः। तदनन्तरम् एतदेव भवति अष्टावधानं शतावधानम् इति वयं चिन्तयामः। अष्टावधानशतावधानयोः मध्ये कः वयं तत्र इष्टतरं किम् इति चेत् अष्टावधानमेव प्रश्नं भवति। शतावधानं गन्तुं अत्यन्तं वेगेन गन्तुं शक्यते, वक्तुं शक्यते, किन्तु अष्टावधाने दृष्ट्वा वक्तव्यं भवति। अष्टावधानं नाम अष्टसु विषयेषु अवधानं प्रदानं भवति। एकः एव मनुष्यः पण्डितः भवति, एकः एव वक्ता भवति। तत्र अष्टौ जनाः तत्र उपविशन्ति, एकैकः एकैकं प्रश्नं पृच्छति विभिन्नविषयेषु। एतेषु एकः विशिष्टः पृच्छकः प्राश्निकः भवति, तस्य नाम सर्वे वयं जानीमः अप्रस्तुतप्रसङ्गः। तस्य वयं नामान्तरं कुर्मः। अप्रस्तुतप्रसङ्गस्य विषये जनरञ्जनभाषणं कुर्मः। केवलम् अप्रस्तुतं नास्ति, जनरञ्जनभाषणम्। अप्रस्तुतप्रसङ्गः सः प्रसङ्गिकः सः किं करोति, तस्य अवधानं नाशयति। अवधानमहोदयस्य अवधानं नाशयति। अवधानं नाशयति नाम कमपि प्रश्नं कृत्वा तमत्र बलात् नीयते एकत्र। उपसर्गेण धात्वर्थो बलात् अन्यत्र नीयते उक्तं किल, तदा तस्य अवधानम् अन्यत्र नीयते तदर्थेन। अतः अप्रस्तुतप्रसङ्गं न जनरञ्जनभाषणम्। अष्टौ जनाः तत्र उपविशन्ति। अष्टसु विषयेषु ये केचित् लिखितुम् इच्छन्ति, पारयन्ति, वाञ्छन्ति, ते शक्नुवन्ति। केवलं नाम उक्तम्। अष्टौ तत्र एकः समस्यां वदति, कमपि समस्यां ददाति, कामपि समस्यां ददाति। तदनन्तरं दत्तपदी इति एकः विषयः अस्ति। समस्या दत्तपदी। तदनन्तरं वर्णना इति एकः विषयः अस्ति। आसुकथनम् इति एकः विषयः अस्ति। निषिद्धाक्षरी इति एकः विषयः अस्ति। तदनन्तरं घण्टागणनं, पुराणं, न्यस्ताक्षरी, व्यस्ताक्षरी, दिनाङ्कं दृष्ट्वा जननदिनाङ्कं ज्ञात्वा तस्य कस्मिन् वासरे सः जातः इति वक्तुं शक्नोमि। 1/1/2/54 सोमवासरः तदा वक्तुं शक्नोति। तदनन्तरं पुष्पगणनं भवति। घण्टागणनं, पुष्पगणनम् इति अष्टौ विषयाः तत्र युज्यन्ते। एकैकं विषयम् अहं वदामि। तत्र अष्टजनाः तत्र उपविशन्ति किल, एकः प्रथमं प्रश्नं करोति, समस्यां वदति। समस्यानां कीदृशी समस्या नाम समस्या एव। कथमपि तस्य निवारणं कर्तुं वयम् अशक्ताः भवामः, परन्तु सः निवारणं कर्तुं शक्नोति। आङ्ग्लभाषायां सन्ति तथा तादृश बहवः बह्व्यः समस्याः सन्ति। तेलुगु संस्कृतभाषायाम् एकं वा द्वौ वा तत्र अहं वदामि। तत्र माडगुनाथमहोदयानाम् अवधाने एका समस्या आगता। केनोपमीयेत सा इति। केनोपमीयेत सा, सा केन उपमीयेत। सा नाम स्त्रीवाचकशब्दः। केन उपमीयेत, उपमानं कर्तुं कथं समर्थः भवति। उपमानं कर्तुं ताम् उपमितुम् अस्माकं समीपे पदानि सन्ति वा इति प्रश्नः। शृण्वन्तु, भवतु नाम न वा, भवति वा न वा, प्रथमं शृण्वन्तु, तदेव अर्थम् आगच्छति।
अनन्तरं गृहगत्वानि विचारयन्तु आगच्छतु चिन्तामः श्रोतव्यं श्रोतव्यं मन्तव्यं विधिध्यासितव्यं किल तदेव श्रवणमनन तत्र एकः अतः शृण्वन्तु यदा कदा वा मध्ये मध्ये तेलुगुभाषां वदामि आवश्यकं चेत् तत्र स्वारस्यस्य उपयोगाय स्वारस्य अपनयनाय स्वारस्य अनयनाय तदा केन उपमीयेत सा इति सः एकां समस्यां तस्य पूर्णम् अहं वदामि कथम् उक्तवान् इति चेत् सः कथं स्वीकृतवान् सा नाम माता सा माता शक्तिः शिवशक्त्याः युक्तो यदि भवति शक्तः प्रभवितुम् इति उक्तवान् कुत्र पुस्तके सौन्दर्यलहरी केन रचितं कः उक्तवान् आदिशङ्कराचार्य श्रीमदादिशङ्करभगवत्पादाः तत्र पूर्वेण वक्तव्यं महापुरुषाणां कृते शङ्करः उक्तवान् रामानुजः उक्तवान् मध्वाचार्यः उक्तवान् अनन्तरं यदा एट्टिआर् उक्तवान् इति यदा एट्टिआर् उक्तवान् एएन्आर् उक्तवान् पुनः पूज्यानां विषये अस्माभिः गौरवम् आवश्यकम् परमपूज्याचार्याः भगवत्पादाः शङ्करभगवत्पादाः नीतवन्तः तथा वक्तव्यं तथा छात्राणामपि अनन्तरकाले अपि अस्माकं गृहे वयं यथा भाषणं कुर्मः तेषां विषये वा सामान्यतः वदामि एकं विषयं मार्गान्तरं वा भवतु किं वक्रपन्था इति वा न चिन्तयन्तु तद् वक्तव्यमेव वदामि यः कोऽपि अस्माकं गृहम् आगच्छति बन्धुः तस्य समीपे वयं सर्वे आनन्देन भाषणं कुर्मः तं प्रोत्साहनं कुर्मः तस्य गमनानन्तरं इति वयं वदामः चेत् किं भवति बालकानां विषये पुत्राणां विषये चिन्तयन्तु कदा चिन्तयन्ति ते पुत्राः तावत्पर्यन्तं जनकः तं बहुमानं कृतवान् गमनानन्तरमेव तस्य निन्दां करोति तदा कीदृशी मनसि तस्य जायते भावः जायते न करणीयं यदा वयं वदामः प्रवर्तनं कुर्मः तदा माता करोति तदा पुत्रिः करोति अनुकरणपद्धतिः अस्ति गृहे तदापि वयम् अस्माभिः गौरवं दातव्यं ये आगच्छन्ति तेषां तदापि एते गौरवं दास्यन्ति तदा सा नाम पार्वतीदेव नाम शक्तिः शक्तिस्वरूपं सा केन उपमीयता कथम् उपमानं करोमि लोके किं किं ददाति कल्पवृक्षः अस्ति कल्पवृक्षः सर्वं ददाति अनन्तरं कामधेनुः अस्ति कामधेनुः सर्वं ददाति चिन्तामणिः अस्ति चिन्तामणिः सर्वं ददाति ददाति चिन्तितवान् कल्पवृक्षं वदामि वा वृक्षः भवति पुल्लिङ्गं भवति वृक्षः पुल्लिङ्गशब्दः किल एषः स्त्रीलिङ्गं न इति चिन्तयति तदनन्तरं कामधेनुः समीचीनमेव पशुः एव एषा महादिल्ली यदा माता अस्ति तदा न वक्तव्यं चिन्तामणिः नाम पदार्थः घरपदार्थः पदार्थः अस्ति एषा पदार्थः नास्ति किल सत्यस्वरूपिणी केनापि उपमानं कर्तुम् अहम् असमर्थः इति ఏమంటావు చెప్పం అంటే ఇక్కడ సా అంటే అమ్మవారిని చెప్పిన శక్తి స్వరూపిణి అని చెప్పని అంటున్నారు. అయితే ఆమెకి సమానమైన వాళ్ళు ఎవరున్నారా అని ఆలోచిస్తున్నప్పుడు మణియా చింతామణియా లేకపోతే కల్పవృక్షమా కామధేనువా ఇవన్నీ ఆలోచిస్తుంటే కల్పవృక్షంతో పోల్స్తామా అంటే అది వృక్షం అయిపోయింది, చెట్టు అయిపోయింది. చింతామణితో పోల్తామంటే అది ఒక రాయి లాంటి పదార్థం అయిపోయిందని. కామధేను అంటే అది జంతువు అయిపోయింది, దేంతో పోల్చాలా అని చెప్పని ఆయన జయలక్ష్మి భారతి మన ఎలా పోల్చాలంటే చెప్పిన దానికి అద్భుతంగా విషయాన్ని గ్రహిస్తే ఆనందంగా సుందరం సమీచనం
समस्याः भविष्यति तादृशी समस्या कालिदासः अस्माकं कालिदासः वयं चिन्तयन्तः किल कालिदासं जानन्ति वा भवति वा कालिदासं कुत्र दृष्टवती कालिदासं कुशालकरे कालिदासः सिनिमा चलच्चित्रं दृष्टवती वा आगतं भवतु इति नागेश्वरराव समीचीनं कालिदासस्य समीपे एकस्मिन् दिने समस्यां दत्तवान् टं टं टटं टं टटटं टटं टा इति समस्या भवति वा टं टं टटं टं टटटं टटं टा मत्स्यान्नकाले मलिनं वराणां राज्याभिषेके मदविह्वलायाः हस्तच्युतो हेमघटो युवत्याः सोपानमार्गेण करोति शब्दं टं टं टटं टं टटटं टटं टा इति पूर्वकृतवान् अर्थात् राज्याभिषेकः महाराजस्य अभिषेकसमये तत्र सर्वाः स्त्रियः सुन्दरस्वरूपा सुन्दरप्रतिरूपा ताः सर्वे अपि सर्वाः अपि अभिषेकं कृतवन्तः तस्मिन् तेषां हस्ते किं भवति घटं भवति कीदृशं घटं भवति प्लास्टिक् घटं वा सप्तघटं वा अस्माकं गृहेषु सप्तु भवति महाराजः अस्ति हेमघटमस्ति तदा जलपातनसमये महाराज्ञः महाराजस्य वदामः राज्ञः किमर्थं महाराजस्य विशेषमस्ति किल महाराजस्य सौन्दर्यं दृष्ट्वा सा मोहितवती सा कुत्र पश्यति सा महाराजस्य सौन्दर्यं पश्यन्नस्ति शुश्रूषा सौन्दर्यं पिबति जलं पुत्रः स्थापयति हस्ततः पात्रं पतति कुत्र तत्र उपविष्टवान् महाराजः सिंहासने सोपानानि सन्ति जलपात्रं हेमपात्रं तत्र पतित्वा पतनानन्तरं शब्दं करोति टं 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 शब्दं करोति तस्य तदपि श्लोकम् उपजाति उक्तं नाम इंद्रवज्र उपेन्द्रवज्रयोः मेलनम् अस्तु तथा तादृश समस्यानां समाधानानि समस्यासमाधानं भवति महाकविः किं करोति चेत् लोकोत्तरविषयान् तत्र आनयति తెలుగులో తెలుగు పాఠాయమపి మారన్నామకర్త మహోదయేన సమస్యాపన్న భరతుడు ఎదిరించి రాముడు భాగమడిగే భరతుడు ఎదిరించి రాముని భాగమడిగే ఇక్కడ మనమైతే పోట్లాడుతాం అన్నైతే కదా ఎంత ఒక అర అడుగు కూడా ఉండదు మనకు తల కలిసిపోతే అన్నయ్యని మన అన్నయ్యలో కలిసిపోతే గొడవ పడుతుంది పోటీకి వెళ్ళిపోతుంది కదా కదమ్మా అడుగుతున్నావు ఇంత పిసరు బంగారం అమ్మది ఇంకో అక్కయ్య చెల్లి ఆపితే ఇంకా గొడవ చేయకు ఇంత పిసరు బంగారం అమ్మది లాగేసి గొడవ చేస్తా దేవా అంత పిసరు మళ్ళీ అలాగా మనమైతే కొట్టుకుంటాం భరతుడిని ఎదిరించాట రాముడిని చాలా బాగా ఏమన్నాడు భరత రామం సమీపం గస్వా హే మమావి భాగం దాపు ఇది కృష్ణవాడు సమస్య కథ చూడనయ్యా చేశాడే అక్కట వనవాస కష్టాలు నీకేనని ప్రారంభిస్తాడు కష్టాలన్నీ నీకేనా నాన్నయ్య కష్టాలన్నీ నీకేనా ఆ కష్టాలు నాకు భావం ఇవ్వవా అని అడిగాట ఆ భావం ఆలోచించండి ఒక గొప్ప భావం భరతుడికి సరిపోయింది కదండి భరత శబ్దస్య తత్ర భరతశబ్దः అర్థవంతः అభవత్ భరతశబ్దः అర్థవంతः అభవత్ ఎందుకని భరతుడంగా మనం చాలా గొప్పగా ఊహించుకున్నాం అనాయాచితంగా వచ్చినటువంటి రాజ్యాన్ని వదిలేసేసి శక్త్వా సర్వం చక్వా కేవలం పాదుకాన్ని శుద్ధుచత్రకత్వా స్థాపయిత్వా నందిగ్రామే కరోతు రాజ్యం రామాగమనకాంక్షయా రామాయణం వాల్మీకి తత్రైవ
चतुर्दशवर्षपर्यन्तं केवलं सेवकरूपेण स्थित्वा राज्यपालनं कृतवान्। अतः तत्र समाधानं नाम समाधानं भवति, चिन्तनं करणीयं। तदेव लोकोत्तरत्वं, समस्यापूर्णं नाम लोकोत्तरत्वं नाम। लोकोत्तरत्वं नाम किम्? आह्लादः, चमत्कारः, अपरपर्यायः, अनुभवसाक्षिकः, जातिविशेषः ఇది జగన్నాథం। కాబట్టి మనం చెప్పినటువంటి పూర్ణంలో కూడా పిచ్చి పూర్ణం పొందేయడం కాదు, ఆనందం కలగాలి, చూసిన వ్యక్తికి ఒక ఆనందం కలగాలి, మహద్ ఆనందం, బ్రహ్మానందం తదా పూర్ణ కరణి పూర్ణ భవతి। తదనంతరం దత్తపది, దత్తపది ఇत्यपि एकः विषयः अस्ति। चत्वारि पदानि दीयन्ते। स्वेच्छ भवतां समीपे किमस्ति चिन्तयतु, पेन्नु, पुस्तकं, गडियारं, मार्गं చెప్పేసి चत्वारि पदानि दत्वा तेन पदैः पदैः श्लोकं वदतु। भावं तेन दीयते, अयं भावः आगन्तव्यः तत्र। तदापि उक्तवान् जडेजा, कुम्ब्ली, काम्ब्ली इत्यादि नाम अस्ति किल, क्रिकेट् क्रीडनं, तैः सार्धं रामायणार्थम् आगतं, रामायणार्थम् अपार्थं रामायणार्थम् आगतवान्। जडेजा रामायण, कुम्ब्ली रामायणे सर्वं, काम्ब्ली कुम्ब्ली रामायणे नाम चिन्तितवान् सः चमत्कारम्। एषा जडेजा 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 नाम संस्कृतभाषायां लडयोरभेदः, लकारस्य लकारस्य मध्ये भेदः नास्ति, तदेव लकारस्य लकारस्य मध्ये भेदः नास्ति, वकारस्य वकारस्य मध्ये भेदः नास्ति, लडयोरभेदः, वपयोरभेदः, रवयोरभेदः इति। अभेदः इति नाम सर्वत्र न करणीयम् इति न, सर्वत्रैव करणीयम् इति न। सर्वं काव्यं మొత్తం అలా రాయడం లేదు, లాకి డాకి భేదం లేదు। కావ్యం మొత్తంలో లా ప్రదేశం ఆడపెట్టుకుంటామా, ఎక్కడైనా వస్తే రావచ్చు చూడటం, అప్పుడు చెప్పుకుంటాం, అంతేకాని మీద కుదరదు కాబట్టి అలాగా। అప్పుడు ఏం చెప్పాడైనా జడేజా, జలేజా, జలేజాత జలేజా, నీటిలో పుట్టింది ఎవరు? రామాయణం ఆంజనేయ స్వామి పెడుతుంటే నీటిలో తినేసిన శ్వాస అక్కడ వెళ్ళిపోయాను ఒకసారి, ఏషా జడేజా అని ప్రారంభించాడు అంటే అలా అర్థం చేసి మళ్ళీ కాంపిటీ గుంపులు ఎలా అంటాడయా, అక్కడ ఉన్నారు వాళ్ళు అంటే ఆయన కొడుతూ ఉంటే వాటిని ఆయన దాన్ని ఆవిడేమో శబ్దం చేసింది, ఏడుస్తుంటాకంటే పిల్లలు అమ్మోమ అంటారు కదా, ఆ అమ్మోమ అంటే ఇలా గుంపులే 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 ఏడ్చింది ఆవిడ। తదా పూర్ణం భవతి, తత్ర లోకోత్తర రూపేణ సమస్యానాం పూర్ణం భవతి చేత్ तथा कवेः व्युत्पत्तिः तत्र प्रष्टुम् अस्माभिः द्रष्टुं शक्यते। सर्वे जनाः आनन्दम् अनुभवन्ति। काव्यस्य उपयोगः उपयोगः कः? काव्योपयोगः आनन्दं, काव्यस्य उपयोगः कः? आनन्दः एव। अतः మంచి కావ్యం ఉంటే राज्यम राज्येन सुकविता यद्यस्ति राज्येन यदि सुकविता अस्ति चेत् तदा राज्यस्य उपयोगः नास्ति मम तादृशपूर्णं भवति एकः। तदनन्तरम् एकः वदति निषिद्धाक्षरीं करोतु। निषिद्धाक्षरी नाम कीदृशं भवति? प्राश्मिकः वदति रामायणे दशरथमहाराजस्य वर्णनं करोतु। येन दशरथमहाराजं वर्णितवन्तः, एषः किं करोति? गा इति वदति, स्यान् करोति। दशरथः अनादि मनसो उन्ति यत् मनसि दशरथः इति, गा इति यदा वदति तदा तत्र प्राश्निकः स्या इति पदस्य तत्र न इति वदति, स्या इति निषेधं करोति। दा తర్వాత వాడు స్యా చెప్పకూడదు, రామానన్నప్పుడు రానంగానే వాడు మానేస్తారు అంటే మా చెప్పకూడదు, ఇంకేద పదం చెప్పాలి, ఉపాసనం చెప్పాలి, దానికి కూడా అడ్డు చేస్తున్నాడు। ఇలా ఒక పదాన్ని ఎన్నుకుంటూ వెళ్ళి నిషేధిస్తుంటే దానికి దాటుకుంటూ వెళ్ళి కావాల్సిన అర్థానికి వెళ్ళిపోవాలి। అది చాలా కష్టమైంది। ప్రతి అక్షరాన్ని నిషేధిస్తుంటారు। ఏకస్య పద అక్షరస్యాపి నిషేధः నిషిద్ధాక్షరీ। తదనంతరం న్యస్తాక్షరీ ఇది ఏకः కార్యక్రమः। न्यस्ताक्षरी अक्षराणि स्थापयति, न्यस्तम् अक्षरं प्रथमपादे एषः अक्षरः। उदाहरणं ददामि, वयं वदामः तत्र पूर्वं संस्कृते एका बालिका अवधानं करोति, इदानीं कुर्वन्ती अस्ति।
जयलक्ष्मी इति 12-वर्षीया बालिका उक्तवन्तः वयं प्रथमपादे प्रथमाक्षरं या इति, द्वितीयपादे चतुर्थाक्षरं दा इति, तृतीयपादे पञ्चमाक्षरं गी इति, चतुर्थपादे चतुरक्षरं दि इति, 4 अक्षराणि 4 अक्षराणि तत्सर्वं तथैव पदं निर्माणं कृत्वा एकैकपदं कथमागच्छति 12 तत्र वीदिकमिति तत्सर्वं भावं चिन्तयित्वा श्लोकरचना करणीया। श्लोकरचना वा संस्कृतस्य विषये वा आन्ध्रनामावधाने पद्यरचना न्यस्ताक्षरी इति एका प्रक्रिया अस्ति। न्यस्त अक्षरे सा एकं पदं चिन्तयति। रामो विग्रहवान् धर्मः रा एकं मा मो वि त्रीणि ग्रा 4 इति एकैकं एकवचनं स्थापयति समीपे अवधाने समीपे वदति। पञ्चमाक्षरं गिरि स्थापनं, चतुर्थाक्षरम् एकाक्षरं प्रथमाक्षरम् अष्टमाक्षरं विना व्यस्तरूपेण अक्षराणि स्थापनं करोति। तदा अन्तिमसमये केन कर्तव्यं सर्वं मनसा चिन्तयित्वा रामो विग्रहवान् धर्मः समीचीनं वयं सर्वे पश्यामः तत्र शृणुमः किल तत्रैव पश्यामः पश्यामः समीचीनं मानवः तादृशी एका प्रक्रिया अस्ति। व्यस्ताक्षरी न्यस्ताक्षरी मध्ये भेदः। पुष्पगणनं भवति मध्ये एकः उपविश्य एषा प्रारम्भः वाक्यं करोति पद्यनिर्माणं कुर्वन् भवति नास्ति एकं पुष्पं तस्य मुखे स्थापयति एकं स्थापयति इत्थं भवति चेत् मध्ये यदा कदा वा एकैकं पुष्पं स्थापयति। चिन्तनं कति पुष्पाणि स्थापितानि मम समीपे चिन्तनं कृत्वा धारणाभिप्रायः। तदनन्तरम् एकः विषयः अस्ति पुराणं नाम केवलं तत्र भागवतं वा भागवतं यत्र कुत्र एकं श्लोकं वा पद्यं स्वीकृत्य सा वदति कुत्र कुतः एषः श्लोकः कुतः स्वीकृतः केन उक्तं तस्य भावः कः इति एतेन पुराणपठनं। तदनन्तरं घण्टागणनं यदा पुष्पगणनं भवति एकः उपविश्य मध्ये घण्टां ताडयति एकं स्वीकृत्य मध्ये एतत् गणनं कृत्वा अन्तिमसमये ज्ञानं तादृशं भवति। इदानीं पूर्वं एषा बालिका घण्टावधानं कृतवती। घण्टावधानं सा प्रक्रिया विशिष्टा अस्ति। तत्र घण्टां वादयति सः तत्र प्रदेशेषु विभिन्नप्रदेशेषु घण्टां वादयति। तदा अत्र वयं तदा ताडयामः का इति वदति अत्र पा इति तदा किमपि तस्य तत्सर्वम् इति वयं वादनं कुर्मः। अन्ते सर्वाणि गणयित्वा सत्यं वद इति भवति। कथं कष्टं भवति घण्टावधानं तदेव नेत्रावधानं तत्र रेखाटयित्वा नेत्रा तत्र निमेलनादिकं करोति तद् दृष्ट्वा अन्यः तत्र लेखनं करोति। सत्यं वा पूर्वम् अनेनैव पूर्वम् एकं कर्कजेन लिखितं तथापि अस्माकं समीपे स्थापयामः। एषः तत्र नेत्रस्य निमीलनं तथा करोति तद् दृष्ट्वा तत्र विद्यमानः एकः सर्वं लिखति। तदा अन्तिमसमये द्वौमपि एकं भवेत् तदा नेत्रावधानं लिखितं वदति। तदा वर्णनं वर्णयति। मम मित्रम् एकमस्ति भवन्तः जानन्ति एव वेमुलवाडग्रामे संस्कृतकलाशालायाम् आचार्यः तिरुलश्रीधरशर्मा इति शतावधानी अहं मिलित्वा पठितवन्तः सीतारामकलाशालायां। मम अधिकः एकः अहम् अवरः सः ज्येष्ठः एकवर्षीयः। तत्र केलेण्डर् अस्ति किल केलेण्डर् मध्ये एका बालिका अस्ति जलमस्ति जलमध्ये पाषाणानि सन्ति एकः शतवचनः कटिमध्ये स्थापयति एकं श्लोकं वदति कृत्वा सप्तति అంటే 1970 వదదు 1900 ఎంత 1900 ఒక వెయ్యి ఇన్సార్లు వేస్తాం ఒకటే నవశత సప్తతి
तस्मिन् संवत्सरे वदामि अहम् उक्तवान् श्लोकं वदतु इति झटिति उक्तवान् प्रवाहे शिलायां पतन्यस्य बाला जानन्ति किल अहमवचितः वा प्रवाहे शिलायां पतन्यस्य बाला विलोलायताक्षी कटाक्षान् किरन्ति कटिन्यस्तहस्ता हसन्ति सगर्वं किमेषा मदीयं मनः करकतीर्थमिति झटिति उक्तवान् आशुरूपेण तादृशवर्णनानि वर्णन्ति चिन्नपडति 30-50 षट्पञ्चाशत् वर्षेभ्यः पूर्वकालविषयः तदा एतत् सर्वं भवति किल मध्ये मध्ये उक्तम् अस्माभिः एकः अस्ति इति सः मध्ये मध्ये वाक्यं करोति अप्रस्तुतप्रसङ्गिकः प्रसङ्गी वयं तस्य नामान्तरं किम् उक्तवन्तः जनरञ्जनभाग्यं करोति जनरञ्जनं करोति सः आनन्देन सर्वे आनन्दं प्राप्नुवन्ति तत्र एकः विषयः अस्ति सः महोदयः समस्याम् उक्तवान् अयं दत्तपदी वर्णनम् एकस्मिन् समये न भवति प्रथमपादं वक्तव्यं तत्र प्रथमचरणे तद् अभवत् एतस्य विषये प्रथमचरणम् इत्थं पञ्चविशेषेषु एकवारं कृत्वा पुनः आगत्य द्वितीयावृत्तौ तस्य प्रथमपादम् उक्त्वा अनेन द्वितीयचरणं वक्तव्यं तदा सर्वं भवति पुनः तृतीयपङ्क्तौ तृतीयावृत्तौ तृतीयचरणं तदा सर्वे चतुर्थपङ्क्तौ आवृत्तौ चतुर्थपादम् अनन्तरं सर्वं एतत् सर्वं कारणरूपेण श्लोकं वदामि नाम समस्या झटिति वक्तव्यं दत्तपदी वर्णना इति वक्तव्यं तादृशधारणा आवश्यकम् एतत् सर्वं मिलित्वा एव अष्टावधानं भवति अष्टावधानविषयः शतावधानस्य अपेक्षया अष्टावधानम् अत्यन्तं कष्टतरं भवति यथा शतावधाने मध्ये शतावधाने निष्ठाक्षरी न भवति शतावधाने न्यस्ताक्षरी न भवति केवलं समस्या दत्तपदी वर्णना आसु चत्वारि पदानि కాబట్టి अतः स्वेच्छारूपेण श्लोकवर्णनमेव भवति तत्र निषिद्धाक्षरे न भवति पुराणं न भवति घण्टागणं न भवति तथा अतः अष्टावधानस्य शतावधानस्य अपेक्षया अष्टावधानं सुखं वा कष्टतरं कष्टतमं भवति सुपर् डिग्री तादृश अष्टावधानविषये तथा नाम अष्टसु विषयेषु किं भवति అది అవధానం కావాలి అవధానం అంటే మనం వేరే పనులు చేస్తూ కూడా ఇప్పుడు అందరికీ తెలుసు కదా కూర్చుంటున్నాం ఆఫీసులో కూర్చుంటున్నాం మాట్లాడుతున్నాం అయితే భర్త భార్యతో మాట్లాడుతూనే ఉన్నాడు ఫోన్లో కొట్టేస్తున్నాడు అక్కడ వెళ్ళిపోతున్నాడు అది కష్టపడుతున్నామే పాపం అలా చేసేస్తున్నారు పిల్లలు కూడా అంతే కాబట్టి ఇలా కష్టపడు చాలా మంది ఉన్నారు మన కష్టావధానం ఎక్కడ పడితే అక్కడ కనబడుతుంది కష్టావధానం కనుక అష్టావధానం అంటే అంత కష్టంగా ఉంటుంది తస్య దర్శనం కరణీయం అస్మాభిः यदि शक्यं भवति भगवतः अनुज्ञा आगच्छति चेत् तृतीयदिनाङ्के अत्रैव भविष्यति आगच्छन्तु पश्यन्तु भगवतः आज्ञा भवति चेत् अस्माकं सर्वेषां कृते बालिकायाः 12-वर्षीया बालिका अस्ति किल जयलक्ष्मी तस्याः संस्कृत अष्टावधानम् अत्र भविष्यति तृतीयदिनाङ्के सेप्टेम्बर् तृतीयदिनाङ्के तत्र पूर्वमस्ति पठद्वयं यदि शक्यं भगवतः अनुज्ञा यदि आगच्छति चेत् सर्वे आगच्छन्तु पश्यन्तु साक्षात् इदानीं मया उक्तं तस्य इदानीं उद्गीर्य उक्तं मया तत्र प्राक्टिकल् भवति तदा अष्टावधानं एतादृशं भवति इति सामान्यरूपेण वयं चिन्तयामः अर्थात् एतस्य उपयोगः कः परिश्रमः अस्ति किल किमर्थं परिश्रमं करणीयः उपयोगः कः धनलाभं वा कीर्ति वा वस्त्रलाभं वा बुद्धेः किं करणं नवीनीकरणं దాన్ని మనం పెంచుకుంటూ పోతాం కొత్త చేసుకోవడం షార్ప్నెస్ బుద్ధికి సూక్ష్మ
कष्टं वदतु तदर्थमेव तदपि बुद्धेः विकासः भवति बुद्धिविकासार्थं नैपुण्यवर्धनाय च भाषाविषयक कोशवर्धनाय च ఎందుకు కోశవర్ధనాయ च అన్నాను ఇందాక మనం చెప్పుకున్నాం నిషిద్ధాక్షరలో రాముడు అన్నప్పుడు చెప్పడానికి రా అనగానే మూడు ఆపేస్తే వీడు ఏం చేయాలి రాముడు అర్థం రావాలి వీడికి రాజా అని ప్రారంభించుకున్నాడు దాన్ని రాజా అనగానే మళ్ళీ రా అంటాడు వాడు రాజున్నాడు ఏమో చెప్పి వాడు దా అంటాడు రాజా దా దానంగానే వాడు నుంచి శా అంటాడు వాడు దశరథ అంటాడేమో శా అంటాడు వాడు అప్పుడు మళ్ళీ వెతుక్కోవాలి పదాన్ని అంటే కోశము వాడికి బుద్ధిలో ఉండాలి కోశాభివృద్ధి అయ్యి కోశం ఎలా వస్తుంది ఎక్కడ వస్తుంది పనులు చేసుకున్నా అంటే పెట్టుకున్నా పఠనం కోశ పఠనం నామ వయం కోశ పఠనీయ అస్మాభిः అమరకోశः పఠనం పఠనీయः కోశः అమరకోశः యస్య జ్ఞానదయా సింధో గోడదుంటే అదే సంధో నమస్కారం జ్ఞానదయాసింధో అన్నింటిలో దాని తర్వాత చదవాలి మనము అది నేర్చుకుంటే త్రికాండామరం నేర్చుకుంటే మా మిత్రులు అనుసరిస్తున్నారు అమర మొత్తాన్ని కూడా కొత్త తాత్పర్యాలు చెప్పేశారు నేర్చుకోండి అప్పుడు మనకి పోషణ చదివితే మనకు అర్థమవుతుంది భాష పెరుగుతుంది పదానికి ఎన్ని పదాలు అనేది తెలుస్తుంది తెలుగులో కావాలంటే ఆంధ్ర భాషాయాం ఆంధ్ర నామ సంగ్రహం పైడిపాటి లక్ష్మణ కవి ఆంధ్రనామ సంగ్రహం ఆంధ్రనామ శేషం సామాన్య గ్రంథాలు మూడునే అవి చదువుతుంటే తెలుగులో పదాలన్నీ తెలుస్తాయి మనకి ఎక్కువ పదానికి కోశ పదాలు సంస్కృతంలో అమరకోశం పదాలు మిగతా కోశాస్త్రంతి వీధిని విశ్వం ఇత్యాది కోశాస్త్రంతి తథాపి అమరకోశ ప్రసిద్ధ బుద్ధి వైసిద్ధ్యాయ విశదమవడం కోసం ఏషా క్రీడా అవధాన క్రీడా భాషా క్రీడా ప్రచలతి ఆనందस्य उपयोगः कः अन्तिमलक्ष्यं किम् आनन्दः आनन्दादेव जन्तविमानि भूतानि जायन्ते तैत्तिरीय भृगुर्वै वारुणिः तदा आनन्दादेव खलविमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्ति संसन्ति అని భృగువులు చెప్పినట్టుగా భృగుర్వై వారుణిः వర్ణం తదముపసార అతిః భగవో బ్రహ్మేతి సగుంభోవాచ అపసా బ్రహ్మ జిజ్ఞాసస్వ తపస్సుతో బ్రహ్మ తెలుసుకోమన్నారు చెప్పేలా స్కూల్లో ఎలిమెంటరీ స్కూల్లో కాన్వెంట్ స్కూల్లో ఆ పిల్లవాడికి ఇచ్చిన హోంవర్క్ అమ్మ చేసి పెట్టేస్తుంది అలా చేసి పెట్టలేదు వాళ్ళు కొడతారు స్కూల్ మాస్టర్లు కూడా వాళ్ళ అమ్మగారు ఇంగ్లీష్ చదువుకోవాలి డిగ్రీ పాస్ అయితే మా పిల్లలు చూసుకునే పాపం ఎందుకంటే విద్యార్థి అలా తాదృశి విద్యా విషయే ఇదానీ మయా యత్కించిద్ ఉక్తం तत् यदुक्तं तत् उपयोगाय भवति अहं चिन्तयामि मम कृते एष अवकाशः दत्तः अतः सर्वेभ्यः नमस्कारः करोमि अधुना कति अष्टावधानिनः तेलङ्गानाराज्ये च आन्ध्रप्रदेशे सन्ति? आन्ध्रप्रदेशे बहवः सन्ति समैक्यान्ध्रप्रदेशे बहवः सन्ति अस्तु समैक्यान्ध्रप्रदेशे कति सन्ति के च ते समैक्यान्ध्रप्रदेशे मम आलोचना संख्या भोः
विंशतिसङ्ख्याकाः 20 अवधानिनः समग्रान्ध्रप्रदेशे सर्वाणि एकत्र एकवारम् आगच्छन्ति वा वाक्यम् उदयते भविष्यति नाम ह्यः दोर्बलप्रभाकरशर्मवर्यः अत्र आगतः विशिष्टातिथिरूपेण अनुग्रहभाषणेन भाषणं कृत्वा अस्मान् अनुग्रहीतवन्तः। ते अपि अष्टावधानिनः अवधानकला विशिष्य तेलुगुराज्ये अवधानक्रिया बहु विशिष्टा अस्ति। प्रायः कर्णाटके अपि अस्ति